Yeah. Okay. शुक्लाम्बरधरं विष्णुं शशिवर्णं सदर्भुजं प्रसन्नवदनं दाये सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् इति। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितचङ्गचक्रकौमोदकी सरसिजं करुणासमुद्रं रातामदिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षट्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्न पाण्ड्यकण्ठादिराजक त्वद्भक्तात्मा चन्दनात्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवाकस्त्यं प्राप्तमादित्यकामम्। कुम्भोदीस् सम्पृतक्रोधभारक सप्तात्मा त्वम् अस्ति भूयं भजेति। शप्त्वा तैनं प्रत्यगात् सोऽभिलेपे लेपे अस्तीन्द्रत्वं स्मृतिः व्यक्तितन्यम्। दुक्ताम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूदभोयौ वशाभिः सर्वाञ्जन्दूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजाननं कदाचित् शैलप्रान्ते कामदान्तः सरस्यां यूदैः सा त्वं प्रणुन्नोभिरेमे। हुहुस्तावद्देवलस्याभिशापात् ग्राहीभूतस्तच्चले वर्तमानक जक्राहैणम् अस्तिनं पाददेशे शान्त्यर्थम् विश्रान्तितोऽसि स्वगानाम् त्वत्सेवाय वैभवा दुर्निरोधम् यद्यन्तं तव वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैगाग्र्यसिद्ध्यै नग्राग्रान्तम् अस्ति वर्यौ व्यतास्त्वम्। आर्तिव्यक्तप्रदज्ञानभक्तिः शुण्डोषिप्तैः पुण्डरीकैः चमर्चन् पूर्वाप्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वकादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणत्वं समस्तं ब्रह्मे साध्यै नागमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् ताक्ष्यारूढ प्रोक्षितो भूपुरस्तात् अस्तीन्द्रं तम् हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यौ व्यतारीः गन्धर्वेऽस्मिन् मुक्तचापे सहस्ती त्वत्सारूप्यं प्राप्य दीप्यते स्म। एतत् वृन्तं त्वां च मां च प्रेगयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् युत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यो विष्णो भाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षट्विंशतितमं दशकं समाप्तं। नारायणाखिल गुरु भगवन्नमस्ते। नारायणाखिल गुरु भगवन्नमस्ते।
अथ सप्तविंशतितमं दशकम् क्षीराप्तिमदने कूर्मावतारवर्णनम् दुर्वाससुरवनिताप्तदिव्यमाल्यम् शक्राय स्वयमुपताय तत्र भूयः नागेन्द्रप्रतिमृदिते चचाप चक्रम् काशान्तिध्वदिधर देवतां सजानाम् शापेन प्रदितजरोद निर्जरेन्द्रे देवेष्वप्यसुरशिदेषु निष्प्रभेषु शर्वत्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्मात्ते स्तुतमहिमा चिरं दतानीं प्रादुष्यन् वरदपुरपरेण दाम्ना हे देवा दिजिजकुलैर्विताय सन्धिं पीयूषं परिमदतेति पर्यशास्त्वम् सन्तानं कृतवति तानवै सुरौके मन्दानं नयति मदने मन्दराद्रिं पृष्टेऽस्मिन् पदरमिवेत्वहन् गगेन्द्रे सत्यत्वं विनिहितवान् पयपयोधौ आदाय द्रुमदत्वासिगु वरद्रां पातोदौ विनिगित सर्वबीजजाले प्रारप्ते मदनविदौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुप्तात्रौ जलोदरे ततानीं दुक्ताप्तौ गुरुधर भारदो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषि प्राणैषि कमडदनुं कठोरपृष्ठाम् वज्रादिस्थिरधर कर्परेण विष्णो विस्तारात् परिगदलक्षयोजनेन अम्बोदेङ्गुगरगदेन वर्ष्मणा त्वं निर्मग्नं क्षितितरनादमुन्निनेथ उन्मग्ने जडिति तथा धराधरेन्द्रे निर्मेतुर्दृढमिग सम्मदेन सर्वे आविशयद्विदयकनोऽपि सर्पराजे वैवश्यं परिशमयन् अभिवृतस्तान् उद्दाम ब्रह्मण जवोन्नमद्गिरीन्द्रन् यस्तैकस्थिरधर अस्त पङ्कजं त्वाम् अप्रान्ते विधिगिरिशताय प्रमोदा उत्प्रान्ता नुनुवुरुपात्त पुष्प हर्षा वर्षाः दैर्यौके भुजकमुखानिलेन तप्ते तेन वै त्रिदशकुलोऽपि किञ्चिदार्ते कारुण्या तव किल तेव वारिवाहाः प्रावर्षणमरगणान्न दैत्यसङ्खान् उद्भ्राम्यत् भगुतिमि नक्रचक्रवाले दद्राप्तौ शिरमदितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्भ्राजन् पवनपुरेश पाहिरोहात् इति श्रीमन्नारायणीये क्षीराप्तिमदने कूर्मवतारवर्णनं नाम सप्तविंशतिं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतमदने कालकूडात् व्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च करलन्तरलाणलं पुरस्तात् जलधेर्वुत्विजकालकालकूटम् अमरस्तुतिवातमोदनिघ्नः क्रीचस्तन्निबभौ भवत्प्रियार्थम् विमत्तस्तु सुरासुरेषु जाता सुरभिस्तां ऋषिषण्यदात्रितामन् हयरत्नमभूतेभरत्नं द्युदरुचाप्सरससुरेषु तानि जगदीश भवत्परा ततानीं कमनीया कमलबभूव देवी
अमलामवलोक्य या विलोलः सकलो विस्पृहां बभूव लोकः त्वयि दत्तहृते तथैव देव्यै त्रिदचेन्दरो मणिपीडिकां व्यधारीत् सकलोपहृताभिशेषणीहैः ऋष्यस्तां श्रुतिकीर्पिरप्य शिञ्चन् अभिषेकजलानुपादिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्ली मणिकुण्डलपीतशेलहरा प्रमुखैस्ताममराधयोन्वभूषन् वरणस्रजमात्तभृङ्गणातां तदती सा कुचकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलित्वरीलविलासमास साध किरीचदृह्णाति सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्च यत्सतैव सर्वरम्ये निगिदा दिव्यनयापि दिव्यमाला उरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावाम् त्वदुर्विलसद्दतीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अधिमोगनविप्रमाततानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमत्ता त्वमेणाम् अधिसम्माननया मगासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वन्ननुदन्वन्दरिरुद्धितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्पितं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमदने कालकूढात्युत्पत्तिवर्णनं लक्ष्मीस्वयंवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम्। अथ एकोनत्रिंशत्तमं दशकम् देवानाममृदो बलदिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु तैतेषु दानशरणानुनुनीय देवान् सत्यत्रोदतितदेव भवत्प्रभावात् उद्यत्स्वयूत्यकलहा दिदिजा बभूवुः श्यामामृचापि वयसापि धनुं ततानीं प्राप्तोऽसि धुङ्गकुशमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे दृष्णाकुला प्रदीययुस्त्वदुदरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामेत्यारूढराग विवशान पियाशतोमून् विश्वस्यते मयि कथं कुलडास्मि दैत्याः इत्यालपन्नभिस्विच्चसितान तानीः मोदासुता कलशमेष तदत्सु सा त्वं दुश्चेष्टितं मम सखत्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्याः लीलाविलास कदिभिः समदा सुतां त्वाम् अस्मात्प्रियं प्रणिनीत्य सुरेषु तेषु जोषं स्थितितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवचको निजरूपमेत्य त्वर्पानुमर्तपरिभीत सुतौ व्यलावीः बद्धसुता हरणयोग्यफलं परेषु तत्त्वाकते त्वयि सुरैर्खलु ते व्यगृह्णन् कोरेदमूर्च्छतिरणे फलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहा विरासी त्वं कालनेमिमदमालिमुखान् जगन्त
चक्रो जगानपलिजम्ब बलान् सपाकान् शुष्कार्तदुष्करवते नमुचौ च लूने पेनेन नारदगिरा नियरुणेन रणन्त्वम् येषा वबुर्धनिज मोहनमागितन्ते श्रुत्वा कुतूहलवान् मगेशक पूतैः समङ्गिरिजया च कदः पतन्ते सुत्वा प्रवीदभिमतन् त्वमोदो त्रोदाः आरामनसी मणि च गन्धुगघातलीला लोलायमान नयनाङ्गमणी मनोज्ञा त्वामेष वीक्ष्य विगलत् वसना मनोभू वेकाधनङ्गरिबुरङ्ग समालिलिङ्ग भूयोऽभिविद्रुतवती मुवदाव्यधेवः वीर्यप्रमोक्षविकसत्परमार्थबोधक त्वन्मानितस्तव मगत्वमुवाच देव्यै तद्दादृशत्वमव निकेतनात् इति श्रीमन्नारायणीये देवानाममृदोपलप्रति प्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीवितदनुक्रवर्तितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकी चक्रे वचेश तव चक्रमुखात् भीतक पुत्रार्तिदर्शनवचा तदधिर्विषन्ना तन्काश्यपन्निजपतिं शरणं प्रपन्ना त्वद्भोजनं तदुतिदं हि वयोव्रताख्यं सा द्वादशाहमशरत्वयि भक्तिपूर्णा तस्यावतौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्राञ्च तामिग भवत्तनयो भवेयम् गोप्यम् अधीक्षेणमिति प्रबलन्न यासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूदश प्रकट वैष्णव दिव्य रूपम् स्वाद्वादशी श्रवण पुण्यदिने भवन्तम् पुण्याश्रमं तव विवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृतदूर्यघोषे पत्वाञ्जलिं जय जयेति नुद पितृभ्यां त्वद्दर्शनेन पडुतमौ वटुरूप माताः तावत् प्रजापतिमुखैरुमनीयमौञ्ची दण्डाचिनाक्ष बलयादिप्रच्यमानः ते दीप्यमान वपुरी च कृदाग्निकार्यक त्वं प्रास्थिता बलिगृहं प्रगृदाश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राक् व्यारुन्वतेव तरणीं चलयन्न यासीः छत्रं प्रोष्मदिरणार्थमिवादधानः दण्डं च दानवजने विवसन्निदातुम् तां नर्मतोऽत्र दडे हयमेतशालाम् आसोदुषित्वयि रुचा तव रुद्ध नेत्रैः पास्वान् किमेष दहनोऽनुसनत्कुमारक योगीनुकोऽयमिति चुक्रमुखैः शशङ्के आनीदमाशु भृगुभिर्मकसाभिभूतैः त्वां रम्यरूपमधुरपुलकावृताङ्कः
भक्त्या समेत्य सुगुरुती परिनिच्य पातौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया कृदुभिर्द्विषेषु विश्वासतोनु तदितं तनिजोऽभिलेपे यत्ते पदाम्बुग्रिशस्य शिरोबिलाल्यं सत्त्वौ विपो कुरुपुरालय पालयेताः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकत्रिंशत्तमं दशकं बलिदर्पहरण अरणवर्णनम् प्रीत्या दैतस्तव धनुमन प्रेक्षणा सर्वतापि त्वामारात्यन् अजितरसयन्नञ्जलीं सञ्जगात मत्तत्किं ते समभिलक्षितौ विप्रसूने वदत्वं विक्तं भक्तं भवनमवनि वापि सर्वं प्रतास्ये तामक्षीणां फलिकिरणमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं समयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां परार्तयामासि तत्त्वं सर्वं देहिति तु निगतिते कस्य आस्यन्यवा स्यात् विश्वेशं मां तिरिपदमिककीयाचसे पालिचस्त्वं सर्वां भूमिं वृणुकिमुनेत्यालपत्वां सतृप्यन् यस्मात्तर्पात् त्रिपदपरिपूर्त्य यक्षमग क्षेपवातान् बन्धं चासावगमद तदर्होऽभिकाटोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् युत्युक्तेऽस्मिन् वरद भवते तादु कामे ततोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थम् मामेतेयं हरिरयमिति व्यक्तमेवापभाषे याचत्वेयै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं तास्याम् एव स्थिरमिति वतन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया तत्तपात्याय तुभ्यम् चित्रं चित्रं सकलमपि स प्रापयतोय पूर्वम् निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाणे मुमुस ऋषयः समाराः पुष्पवर्षम् दिव्यं रूपं तव च तदितं पश्यता विश्वभाजा उच्चैरुच्चैर्वृत तवदीकृत्य विश्वाण्डभाण्डम् त्वत्पादाकृन्निजपदकदं पुण्डरीकोद्भवेऽसौ कुण्डीतो यैरसिचद पुनाद्यज्वलौ विश्वलोकान् हर्षोत्कर्षासु बहुननृते केचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावत्तैत्या त्वनमतिमृते भर्तुराप्रप्तयुक्ताः ते वो भेदै बहुधनुचरै सङ्कता भङ्गमापन् कालात्मायौ वस्ति पुरतो यत्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा तेदपातालमापुः पाशैर्बत्तं पतकपतिना दैत्यमुच्चैरवादीः तार्तीयं दिश मम पतं किं न विश्वेश्वरोऽसि पादं मूर्धनि प्रणय भगवन् इत्यकम्पौ वदन्तं प्रह्लादत्तं स्वयमुपगतो मानयन्न
स्तवित्वा दर्पोचित्तै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुतिरिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भजस पुनरित्यन्वगृह्णापलिन्तं विप्रैः सन्दानितमगवरपाहि वातालयेश इति श्रीमन्नारायणीये फलितर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम्। पुरा हैगिरिवमगासुरेण षष्ठान्तरान्तोऽत्यदकाण्ठकल्पे निद्रोन्मुखब्रह्ममुगात्रितेषु वेत्तेष्वधिसः किल मत्स्य रूपम् सत्यव्रतस्य त्रमिलादिभर्तुः नदीजले तर्पयतस्ततानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्ययता कश्चन पालमीनक क्षिप्तञ्जले त्वां सखितौ विलोक्य निन्येऽम्बुपात्रेण मुनिस्वकेकं स्वल्पैरहोभिः कलशीं च कूपं वाभिं शरच्चानशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदुर्क्षुमेणं सप्तागमास्वेदि वदन्य यासीः प्राप्ते द्वदुग्देहनिवारिदारा परिप्लुते भूमिदले मुनीन्द्रग सप्तर्षिभिः सार्धमपारवारिन् युत्कूर्ममाणश्चरणै ययौ त्वां तरां त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्बकम्प्रेषु च देशभूयक त्वमम्बुधेराविरभूर्महीयान् दशाकृतिर्योजनलक्षदीर्घां तथा नमुच्चैतरतेजसं त्वां निरीक्ष्य तुष्टा मुनय त्वदुक्त्या त्वदुङ्गशृङ्गे धरणिं भवन्तुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगत् विपाकान् संस्तूयमानो निर्वरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावतौ सप्तमुनिन् पुरोवत् प्रस्ताप्य सत्यव्रतभूमिपं तं वैवस्वदाख्यम् अनुमादधानक क्रोधातयग्रीवम पितृतोभूः त्वदङ्गशृङ्गशतवक्षसन्तं निपात्य दैतन्निगमान् गृहीत्वा विरिञ्च ये प्रीतहृते दतानक प्रभञ्जनाकारपदे प्रभायाक इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते।